तया मयि भावं परं गतः प्रियोऽहं ते प्रजानाथ यत्ते शिवगुरुगणमण्डलः नैवेद्यकामभूतानां यदनुयोगः ब्रह्मा भवो जन्मश्च अनो विघ्नेश्वरः विबुधयो महावेद्य भूतानां भूतिहेतवः तमो वेदयं ब्रह्म तनु विद्यां क्रियाकृतिः अङ्गानि ततो जात धर्म आत्मा संवत्सरः अहमेवासमेवाग्रे नान्यत् किञ्चान्तरं बहिः संज्ञानमात्रमव्यक्तं प्रसुप्तं विवशिष्टतः निर्यन्तमुनेनन्दे गुणतो गुणविग्रहः यदा सीतैरेवाद्य स्वयं समभूतः सर्वै यदा महादेवो मम वीर्यो प्रवृत्तितः तेने गिरिरात्मानः उद्यतः सर्वकर्मणि अधमे विहितमेव तमो तत्त्वदधारणं न भविष्यसु युष्मान् येनादापश्चित् विभुः एषा पञ्चजनस्याङ्ग दुहिता वै प्रजापतेः असंज्ञा पतिः प्रदेशद्विकृतां विदुनप्ययाधर्मस्तं प्रजासत्तमिदं पुनः विदुनप्ययाधर्मिण्यां पूरिशो भावयिष्यति तत्त्वदस्ता प्रजा सर्वा विधिपूयमानया मदीयया भविष्यन्ति हरिष्यन्ति न मे बलिं